स्वामिनः स्वस्ति मंत्रार्थाः सत्याः सहबलाः समृद्धाः सन्तु भवन्तो महान्तो नुगुण्ठन्तु अस्य देवदेवस्य भगवतो नारायणस्य श्रियःपदे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य श्री श्रीनिवासस्वामिनः नित्यं पूर्णाराधनं भूयादिति भवन्तो महान्तो नुगुण्ठन्तु नित्योत्सवपक्षोत्सवमासोत्सवसंवत्सरोत्सवाः अहरः अभिवृद्धिप्रदो भूयादिति भवन्तो महान्तो नुगुण्ठन्तु आदराराधनेन भगवान् सर्वात्मकः सुप्रीतः सुप्रसन्नो वरदो भूत्वा सर्वेषां भक्तजनानां क्षेमस्थैर्यवीर्यविजयाभयायुरारोग्य ऐश्वर्याभिवृद्धिप्रदो भूयादिति भवन्तो महान्तो नुगुण्ठन्तु सर्वे जनाः सुखिनो भवन्तु समस्तसन्मङ्गलानि सन्तु राजा धार्मिको विजयी भवतु देशो